प्यारे भक्तों, आज बुधवार का दिन विघ्न विनाशक भगवान गणेश जी का दिन माना गया है। साथ में ही आज शिव प्रदोष है, इसलिए आज का दिन भगवान गणेश जी और भगवान शंकर जी की पूजा अर्चना करने का सबसे उत्तम दिन माना जाता है। ऐसी मान्यता है कि जिस बुधवार को प्रदोष पड़ जाता है वह बुधवार कई गुना अधिक शक्तिशाली हो जाता है। यानी आज के दिन भगवान गणेश जी की पूजा अर्चना करने से भगवान गणेश जी के साथ ही भगवान शंकर जी का भी आशीर्वाद प्राप्त होता है, जिससे सुख समृद्धि, धन दौलत, यश वैभव में अप्रत्याशित वृद्धि होती है। प्यारे भक्तों, आज हम आपको भगवान गणेश जी का जो गुप्त चमत्कारी मंत्र बताने वाले हैं, यह मंत्र भगवान गणेश जी का सबसे प्रिय और सबसे शक्तिशाली मंत्र माना जाता है। हमारे धर्म ग्रंथों में लिखा गया है कि बुधवार के दिन भगवान गणेश जी के इस गुप्त मंत्र का जो भी भक्त जाप या श्रवण करता है उसके सभी दुख कष्ट दूर हो जाते हैं। भगवान गणेश जी की कृपा से उसके सभी मनोरथ पूर्ण होते हैं। इसलिए इस गुप्त मंत्र को सर्व मनोकामना पूर्ति मंत्र भी कहा जाता है। ऐसी मान्यता है कि आपके मन में जो भी कामना हो उसे मंत्र जाप या श्रवण करने से पहले मन ही मन में भगवान गणेश जी से मांगकर मंत्र का 108 बार जाप या श्रवण करें। आपकी मनोकामना बहुत जल्दी अवश्य पूरी होगी। प्यारे भक्तों, आइए भगवान गणेश जी के इस सर्व मनोकामना पूर्ति मंत्र को कम से कम 108 बार सुन लेते हैं। लेकिन उससे पहले सभी भक्तों से एक प्यारा सा निवेदन है, वीडियो पसंद आए तो दिल से एक लाइक करिएगा और इसी तरह के कल्याणकारी वीडियो आगे भी देखने के लिए हमारे चैनल मंत्र की विद्या को सब्सक्राइब करके कमेंट में जय गणेश जी, हर हर महादेव जरूर लिखें। प्यारे भक्तों, आइए मंत्र की शुरुआत कर लेते हैं। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं। धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं। धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ ददानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं। धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जया लिङ्गितमाब्धिपुत्रया लक्ष्मी गणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं। धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्र्या लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं। धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं। धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटं त्रिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया। लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरो दधानं कराग्रगं स्वर्णघटमतिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया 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 लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रवरौ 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 दधानं कराग्रगं स्वर्णघटमतिनेत्रं धृताब्जयालिङ्गितमाब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे।